ॐ नमो वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः दुर्वासा सुरवनिदात्तदिव्यमाल्यं चक्राय स्वयमुपदाय तत्र भूय नागेन्द्रप्रतिमृतिदेशशापशक्रम् काक्षान्ति स्तुतिदर जाना सजाना शावेन प्रथिदजरे च निर्जरेन्द्रे देवेशप्य निष्प्रभेषु शर्वाद्या कमलजमेत्य सर्वदेव निर्वाणप्रभव समं हवन्दमावु ब्रह्माद्यै चिरं ददानि प्रादुक्षन् वरद पुरपरेण धाम्ना हे देव दिदिजगुलैर्विधाय सन्धिम् पीयूषम् परिमथदेति पञ्जशास्त्वम् सन्धानं कृतमदिदानवैसुरौखे मन्धानं नयति मदेन मन्दराद्रिम् भ्रष्टेऽस्मिन् बेदरमिवद्वहन् खगेन्द्रे सद्यस्त्वं विनिहितवान् पय पयोधो आधाय ध्रुतमथवासु वरत्र पाधोधौ विनिहित सर्वबीजजाले प्रारब्धे मथनविधौ सुरासुरैस्तै व्याजात्वम् भुजगमुखे करो सुरारे शुक्ताद्रौ क्षुभिदजलोदरे तदानीम् दुग्धाब्धौ गुरुदरपारदो निमग्ने देवेषु व्यथितमेषु तत्प्रियैषि प्राणैषि कमठधनुम् कठोरपृष्टा वज्रादिस्थिरधर कर्परेण विष्णो विस्तारान् परिगतरक्षयोजनेन अम्भोदे कुहरगदेन वर्ष्मणात्वम् निर्मग्नंधरनाथमुन्निरेग्ने झटिति तदा धराधरेन्द्रे निर्मेडमिग सम्मदेन संवे आविश्व सर्पराजे वैवश्यं परिशमयन् उद्दामभ्रमणजवनमल्गिरेन्द्रज्ञस्तैक स्थिरधरहस्तपङ्कजम् त्वाम् अभ्रान्ते